नियतिकृत नियम रहितां लादैकमयीमनन्य परतन्त्रां नवरसरुचिरां निर्मितिमादधति भारती कवेर्जयति। गते शनिवासरे समालंकारस्य उपरि विचारः जातः। तत्र साररूपेण अवगतम् यत् द्वयोः पदार्थयोः संबंधः यदि अनुरूपः न भवति, अनुचितः अनुरूपः भवति, तत्र समालंकारः भवति। अनुरूपः संबंधः समालंकारः वर्तते। समालंकारे द्वयोः पदार्थयोः उचितः संबंधः वर्ण्यते। अद्य विषमालंकारस्य विचारस्य अवसरः वर्तते। अयं विषमालंकारः समालंकारात् विपरीतः अस्ति। अनुरूपः संसर्गः समालंकारः, किंतु अननुरूपः अयोग्यः अनुचितः संबंधः विषमालंकारस्य विषयः भवति। विषमालंकारे द्वयोः संबंधिनोः पदार्थयोः यः संसर्गः वर्ण्यते, यः संबंधः वर्ण्यते, स अनुरूपः न भवति। समालंकारस्य विपरीतत्वात् अयम् अलंकारः विषमपदेन उच्यते। अयं विषमालंकारः मुख्य रूपेण चतुर्विधः भवति। अस्य लक्षणं काव्यप्रकाशे एवं प्रतिपाद्यते। क्वचिद् यदति वैधर्म्यात् न श्लेषः घटनाम् इयात् कर्तुः क्रियाफलावाप्तिः नैवानर्थश्च यद्भवेत् गुणक्रियाभ्यां कार्यस्य कारणस्य गुणक्रिये क्रमेण च विरुद्धे यत् स एष विषमो मतः। अत्र प्रथमः विषमालंकारः प्रतिपाद्यते। क्वचित् कुत्रचित् स्थले श्लेषः। अत्र श्लेष शब्दस्य अर्थः वर्तते संबंधः। तर्हि संबंधः द्वयोः एव भवति, एकस्मिन् न भवति। अतः संबंधिनोः इति पदस्य अध्याहारः
अत्र कर्तव्यः। तो द्वयोः संबंधिनोः श्लेषः संबंधः यत्र अलंकारे घटनाम न ईयात्। घटना शब्देन अत्र श्लाघ्यत्वरूपः अर्थः, उपपद्यमानत्वरूपः अर्थः, संगतत्वरूपः अर्थः विवक्षितः अस्ति। तद्वयोः संबंधिनोः श्लेषः संबंधः यत्र घटनां श्लाघ्यताम् उपपद्यमानताम् न ईयात् प्राप्नुयात्। तत्र प्रथमः विस्मालंकारः भवति। तद्वयोः संबंधिनोः श्लेषः संबंधः यदि श्लाघ्यः न भवति, उपपद्यमानः न भवति, अनुचितः भवति। तद्वयोः संबंधिनोः अनुचितः अनुपपन्नः असंगतः संबंधः विस्मालंकारः वर्तते। अत्र प्रश्नः भवति द्वयोः संबंधिनोः यः संबंधः तत्र श्लाघ्यत्वं कथं न भवति। श्लाघ्यत्वस्य यः अभावः भवति तस्य कारणं किं वर्तते। तत्र उत्तरं दीयते अतिवैधर्म्यात्। द्वयोः संबंधिनोः अतिवैधर्म्यं भवति, विरुद्धधर्मवत्वं भवति। ययोः संबंधिनोः संबंधः अत्र वर्णनायाः विषयः भवति, तयोः संबंधिनोः अतिशयेन वैधर्म्यं भवति विरुद्धधर्माणौ तौ संबंधिनौ भवतः। तो अति विरुद्धत्वात्, अति विरुद्धधर्मत्वात् संबंधः श्लाघ्यः न भवति। निष्कर्ष रूपेण वक्तुं शक्यते यत् विरुद्धधर्मणोः संबंधिनोः वर्ण्यमानः अननुरूपः अनुचितः संबंधः विस्मालंकारः वर्तते। अयं प्रथमः विस्मालंकारः। द्वितीयः वर्तते कश्चित् कर्ता इष्टं फलं प्राप्तुं यत्नं करोति, किंतु स इष्टं फलं न प्राप्नोति, किंतु अनर्थस्यापि प्राप्तिः तस्य भवति। तो कर्तुः क्रियाफलावाप्तिः, कर्तुः क्रियायाः
यत्नजन्यायाः क्रियायाः यत् फलं वर्तते तस्य अवाप्तिः प्राप्तिः न एव यत् भवेत्, यत् न भवेत्, किंच अनर्थश्च संभवेत्, अनिष्टस्य प्राप्तिः भवेत्। तदापि विस्मालंकारः भवति। कस्यचित् कर्तुः क्रिया फलस्य अप्राप्तिः अनर्थस्य प्राप्तिश्च द्वितीयः विस्मालंकारः वर्तते। अत्र कर्ता इष्टलाभाय यत्नं करोति तेन क्रिया भवति, किंतु क्रियाफलं न प्राप्नोति। प्रत्युत वैपरीत्येन अनर्थस्यापि प्राप्तिः भवति। कर्तुः क्रियाफल प्राप्तिः न एव यत् भवेत् अनर्थश्च भवेत्, तत् क्रियाफला वाप्ति भवनम अनर्थ भवनम अनर्थ प्राप्ति द्वितीयः विषमालंकारः वर्तते। अग्रे उच्यते नियमः वर्तते यत् कारणगुणाः कार्यगुणान् आरभन्ते। यदि तन्तुः रक्तवर्णः भवति तर्हि पटस्यापि वर्णः रक्तः भवति। पटस्य समवायी कारणम यह तंतुः वर्तते। समवायी कारणानि यानी सूत्राणि सन्ति, तन्तवः सन्ति। तो तंतुषु समवेतं यत् रक्तत्वं वर्तते, तंतुषु समवेतः यः गुणः भवति स एव गुणः पटरूपस्य कार्यस्य गुणान् आरभते। कार्यगुणान् प्रति असमवायी कारणं भवति। तो कारणगुणाः कार्यगुणान् आरभन्ते इति नियमः वर्तते। किंतु यत्र काव्ये एवं वर्ण्यते कारणस्य यह गुणः वर्तते तस्मात् भिन्नः यदि कार्यस्य गुणः भवति तदा तृतीयः विषमालंकारः भवति। कारणगुणात् विरुद्धः यदि कार्यगुणः वर्ण्यते तदा तृतीयः विषमालंकारः भवति। एवं कारणस्य यत् कार्यं भवति कार्यस्य यत् कार्यं भवति तत् उभे यदि विरुद्धे भवतः
तदापि विस्मालंकारः भवति। एवं कारण गुणात् विरुद्धस्य कार्य गुणस्य वर्णनम विस्मालंकारस्य विषयः भवति। एवमेव कारणस्य यत् वर्तते कार्यम्, तत् कारणस्य कार्यं भिन्नं भवति। तत् कारणजन्यं यत् कार्यं वर्तते तस्य कार्यस्य च क्रिया भिन्ना भवति। अत्र चतुर्थं विषमं भवति, यत्र कारणस्य क्रिया भिन्ना भवति, कार्यस्य च क्रिया भिन्ना भवति, भिन्नत्वेन वर्ण्यते। प्रायेण एवं लोके दृश्यते कि सज्जनः यः वर्तते, तो सज्जनस्य कार्यं भवति उपकारः। अतः सज्जनस्य यः पुत्रः वर्तते, सज्जनजन्यः यः पुत्रः, सज्जनस्य कार्यभूतः यः पुत्रः, तस्य पुत्रस्यापि स्वभावः उपकारः एव भवेत्। कारणस्य पितुः कार्यं वर्तते उपकारः, तर्हि पितुः कार्यभूतः यः वर्तते पुत्रः, तस्यापि कार्यम् उपकारः एव भवेत् इति उचितं वर्तते। किन्तु तथा यत्र न वर्ण्यते। कारणस्य क्रिया भिन्ना भवति, तद् विरुद्धा क्रिया च कार्यस्य भवति यदा, तदा चतुर्थः विस्मालंकारः। एवं अति वैधर्म्यात् द्वयोः संबंधिनोः संबंधस्य अननुरूपत्वम् एकः विस्मालंकारः प्रथमः। द्वितीयः कर्तुः क्रिया फल प्राप्तेः अभावः अनर्थस्य संभवश्च द्वितीयः विस्मालंकारः भवति। एवं कारणस्य गुणक्रियाभ्यां कार्यस्य गुणक्रिये क्रमेण यदि विरुद्धे यत् भवतः स एष विषमो मतः। तो क्रमेण इति कारिकायां प्रयुक्तं, तेन कारणस्य गुणात् कार्यस्य विरुद्धः गुणः यत्र वर्ण्यते स तृतीयः विस्मालंकारः। एवं कारणस्य क्रियातः विरुद्धा कार्यस्य क्रिया वर्ण्यमाना चतुर्थः विस्मालंकारः वर्तते। अत्र चतुर्षु अपि विस्मालंकारेषु संसर्गः यः भवति संबंधः, तस्य संबंधस्य अनुचितत्वम्, अननुरूपत्वं वर्तते।
संसर्गस्य अननुरूपत्वं चतुर्ष्वपि विषमभेदेषु अनुस्यूतम् अस्ति। अतः अननुरूप संसर्गः विषमालंकारः इति सामान्यं लक्षणं पर्यवस्यति। विरोधाभासालंकारे द्वयोः पदार्थयोः एकाधिकरणत्वेन वर्ण्यमानः विरोधः एव चमत्कारी भवति। असंगत्यलंकारे कार्यकारणयोः वैयधिकरण्यम् एव चमत्कारी भवति। अत्र विषमालंकारे अननुरूपः विरुद्धयोः पदार्थयोः अननुरूपः यः वर्तते संसर्गः, स संसर्गः एव मुख्य रूपेण चमत्कारी भवति, चमत्कार जनकः भवति, चमत्कार विषयः भवति। एवं विषय भेदात् एषु त्रिषु अलंकारेषु भेदः वर्तते। विरोधालंकारे चमत्कार जनकः विरोधः भवति। असंगत्यलंकारे कार्यकारणयोः वैयधिकरण्यं भिन्नाधिकरणत्वं चमत्कारजनकं भवति। अत्र तु विरुद्धयोः द्वयोः पदार्थयोः वर्ण्यमानः संसर्गः चमत्कारी भवति। तर्हि अननुरूप संसर्गत्वम् एतेषु चतुर्षु भेदेषु अनुस्यूतं वर्तते। कारिकायां यदुक्तं तदेव वृत्तौ प्रतिपाद्यते। द्वयोरत्यंत विलक्षणतया यत् अनुपपद्यमानतयैव योगः प्रतीयते तत्प्रथमं प्रथमः विषमालंकारः। यच्च किंचित आरभमाणः कर्ता क्रियायाः प्रनाशात् न केवलम् अभीष्टं यत् फलं तत् न लभेत यावत् अप्रार्थितम् अपि अनर्थं विषयम् अनिष्टं विषयम् आसादयेत्। तथा सत्यपि कार्यस्य कारण रूपानुकारे तयोः गुणौ क्रिये च परस्परं विरुद्धतां व्रजतः स समविपर्ययात्मा चतुरूपो विषमः इति वृत्तौ प्रतिपादितम्। समविपर्यय रूपः समालंकार विपर्यय रूपः अयं चतुरूपः विषमालंकारः वर्तते। अत्र चतुर्णां भेदानाम् उदाहरणानि क्रमेण दीयन्ते। तत्र प्रथमः विषमालंकारः प्रदर्श्यते श्रीसादपि मृद्वंगी क्वेयमायतलोचना अयं च क्व कुकूलाग्नि कर्कशः मदनानलः। अत्र कस्याश्चित् विरहिण्याः विषये
उच्यते आयत लोचना इयम। आयते दीर्घे लोचने यस्याः सा इयम आयत लोचना दीर्घलोचनाया वर्तते सा शिरीषादपि मृद्वंगी अस्ति। शिरीष पुष्पम पुष्पेषु अतीव मृदु कोमलम भवति किंतु तस्मात् शिरीष पुष्पादपि अस्याः अंगानि मृदूनि सन्ति। मृदूनि अंगानि यस्याः सा मृद्वंगी। शिरीषादपि मृद्वंगी दीर्घलोचना एषा नायिका क्व वर्तते कुत्र वर्तते। क्व शब्दः विरोधं प्रतिपादयति कुत्र अस्ति। तस्यां शिरीषादपि मृद्वंग्यां नायिकायां मदनानलः कामानलः जह जातः स कामानलः अयं क्व वर्तते। अयं पुरस्तात् अनुकूयमानः कामानलः क्व वर्तते। द्वयोः महदन्तरम् अस्ति। कामानलः मदनानलः कीदृशः अस्ति। कुकूलाग्निकर्कशः अग्निकर्कशः अग्निवत् कठोरः निर्दयः यथा अग्निः। कोमलानि शिरीष पुष्पानि अपि दहति तथैव अयं मदनानलः। अस्याः शिरीषादपि कोमलानि कोमलतराणि अंगानि दहति तो अग्निकर्कशः वर्तते। तत्रापि तत् उच्यते कः अग्निः तो कुकूलाग्निः। कुकूलानाम् अग्निः करीषाणाम् अग्निः अथवा तुषाणाम् अग्निः। कुंभकारः घटादि मृत्तिका पात्राणां पाचनार्थं यम अग्निम जनयति करीषादिभिः शुष्क गोमयादिभिः तुषादिभिः धान्यत्वग्भिः यह अग्निः कुंभकारेण प्रयुज्यते घटादीनां मृण्मय पात्राणां पाचनाय। स कुकूलाग्निः वर्तते। स अतीव दाहकः भवति अतीव कठोरः भवति। मृत्तिकामपि कठोरां स पचति। तो कुकूलाग्निवत् कर्कशः कठोरः अयं मदनानलः क्व वर्तते। अत्र क्व क्व इति शब्देन तस्याः नायिकायाः मदनानलस्य च अतिवैधर्म्यं सूचितं। विरुद्धधर्माणौ एतौ नायिकायाम् अतिमृदुत्वं वर्तते। मदनानले च अति कर्कशत्वं कठोरत्वं वर्तते। कठोरत्वं मृदुत्वात् विरुद्धं भवति एवं कठोरत्वात् मृदुत्वं विरुद्धं भवति। तो एतौ तो विरुद्ध धर्माणौ स्तः। आयतलोचनायाः नायिकायाः अंगेषु यत् मार्दवम् ततः विरुद्धः धर्मः कर्कशत्वं मदनानले वर्तते। तो अनयोः अति विरुद्ध धर्मणोः आयतलोचना नायिका
या वर्तते तस्याः त आयत लोचना मदनानलयोः। अत्र संबंधः वर्णितः, संसर्गः वर्णितः। मदनानलः अस्यां नायिकायां जातः। तो अनयोः यः संसर्गः वर्तते, वर्ण्यमानः संबंधः, असौ संबंधः अनुचितः अस्ति, अनुपपन्नः अस्ति, लोकदृष्ट्या शास्त्रदृष्ट्या च अनुपपन्नः। उभौ पदार्थौ अयोग्यौ, तो अयोग्ययोः अत्र योगः यः वर्णितः स योगः यः वर्तते, श्लेषः संबंधः, स संबंधः घटनां न प्राप्नोति, श्लाघ्यताम् अत्र न प्राप्नोति। मदना नलस्य आयतलोचनायाश्च एष संबंधः यः वर्तते स संबंधः श्लाघ्यः नास्ति। कठोरस्य कठोरेण संसर्गः, मृदोः मृदुना संसर्गः यदि भवति तर्हि स संसर्गः अनुरूपः भवति, तत्र तु समालंकारः भवति इति पूर्वं प्रतिपादितम्। एवं अत्र नायिका मदनानलयोः अत्यंत वैलक्षण्यात् तयोः संबंधः अनुपपद्यमानः यत्र वर्तते इति क्व क्व इति शब्दद्वयं यत् प्रयुक्तं तेन बोध्यते। अतः अत्र विषमालंकारः प्रथमः अस्ति। द्वितीयः विषमालंकारः उच्यते यत्र कश्चित् कर्ता अभीष्टं फलं प्राप्तुं यत्नं करोति, क्रियां करोति, किंतु अभीष्टस्य प्राप्तिः न भवति, अपितु अनिष्टस्य प्राप्तिः अपि, हानिः जायते। तस्य उदाहरणं दीयते। सिंहिकासुत संत्रस्तः शशः शीतांशुमाश्रितः जग्रसे साश्रयं तत्र तमन्यः सिंहिकासुतः। चंद्रे यः कलंकः दृश्यते स शशः अस्ति इति प्रसिद्धिः वर्तते। अतएव शशांकः शशधरः इति चंद्रः उच्यते। अत्र कविना उच्यते शशः पूर्वं क्वचित् पृथिव्याम् अरण्ये आसीत्, तस्य शशस्य भयं वर्त आसीत्। सिंहिकायाः सुतात्, सिंहिका या वर्तते सिंही, तस्याः सुतः यः वर्तते शिशुः सिंहः, तस्मात् स त्रस्तः आसीत्। स शशः शीतांशुं चंद्रम आश्रितवान् कि अत्र कथम आगमिष्यति स सिंहिकायाः सुतः। अतः आत्मत्राणार्थम शशेन चंद्रस्य आश्रयन रूपा क्रिया कृता, चंद्रम आश्रितवान्। तो सिंहिका सुतात् सिंहिकायाः सिंह्याः सुतात् संत्रस्तः शशः शीतांशुम् आश्रितः चंद्रम आश्रितः। तर्हि त्राणार्थम तेन
चंद्राश्रयन रूपा क्रिया कृता, तो क्रियायाः फलं तत्र अस्ति त्राणम, किंतु त्राणम तु तत्र दुर्लभम जातम्। तत्र अन्यः सिंहिकासुतः यः वर्तते स प्राप्तः, सिंहिकायाः अन्यः सुतः। सिंहिका शब्दः श्लिष्टः वर्तते। सिंहिका इत्यस्य अर्थः सिंही अपि भवति, सिंही और सिंहिका वर्तते राहु नामकस्य दैत्यस्य माता। अतः सिंहिकायाः सुतः यः वर्तते राहुः, स राहुः केवलं ससम एव न ग्रसितवान् अपितु ससस्य आश्रयदाता यः वर्तते चंद्रः, सोपि ग्रस्तः। तो सिंहिका सुत संत्रस्तः, सिंहिकायाः सुतात् संत्रस्तः भीतः ससः शीतांशुम् आश्रितः, किंतु तं शसम् अन्यः सिंहिकासुतः अर्थात राहुः न केवलं तमेव जग्रहे अपितु साश्रयं तम्। आश्रयः यः वर्तते चंद्रः, तेन सहितं शसं राहुः ग्रसितवान्। एवं अत्र शसरूपः यः वर्तते कर्ता, स कर्ता सिंहिकासुतात् त्राणार्थं त्राण रूपम इष्टं फलं प्राप्तुं चंद्रे आश्रयन रूपां क्रियां कृतवान्। तो अस्याः आश्रयन रूपायाः क्रियायाः फलं वर्तते आत्मत्राणम्, किंतु त्राणम त्राण रूपम इष्टम फलम तु नहीं एव प्राप्तम, प्रत्युत अनिष्टस्य प्राप्ति ही जाता, त्राणाभावस्य प्राप्ति ही जाता। तत्रापि स्वकीय त्राणाभावस्य एव प्राप्ति ही नास्ति। यह आश्रयं दत्तवान् चंद्रः सोपि विपत्तिग्रस्तः जातः। अतः अनर्थस्य यत्र प्राप्तिः वर्तते इष्टस्य त्राणस्य च प्राप्तिः नैव जाता। अत्र सिंहिका शब्दे श्लेषः तद्वशादेव चमत्कारः। सिंहिका शब्द वाच्यः सिंही रूपः अर्थः भिन्नः, एवं सिंहिका शब्द वाच्यः राहुमातृरूपः अर्थः भिन्नः अस्ति, किंतु सिंहिका रूपेण एकेन शब्देन वाच्यत्वात् द्वयोः अत्र अभेदाध्यवसायः वर्तते। अतिशयोक्तिः मूल रूपेण अत्र चमत्कारिणी वर्तते। अतः अन्ते तु विरोधः निवर्तते। एवं द्वितीयः अत्र विषमालंकारः भवति। अत्र त्राणरूपाय फलाय कृताया क्रिया वर्तते आश्रयण क्रिया, तस्याः त्राणाभावेन सह यह अत्र संबंधः वर्णितः स अनुरूपः नास्ति।
यतो हि क्रियायाः सम्बन्धः यदि त्राणेनैव निष्पन्नः भवेत् तदा तु अनुरूपः सम्बन्धः भवेत्। एवं द्वितीयः विस्मालंकारः यत्र उक्तः। तृतीयः उच्यते कारणगुणात् विरुद्धः यत्र कार्यगुणः वर्ण्यते। सद्यः करस्पर्शमवाप्य चित्रं रणे रणे यस्य कृपाणलेखा तमाल नीला शरदिन्दु पाण्डु यशस्त्रिलोक्याभरणं प्रसूते। कश्चित् राजा वर्तते यस्य राज्ञः कृपाणलेखाजा वर्तते। यह खड्गः वर्तते तो कृपाणलेखा जास्ति खड्गरेखा सा वर्तते तमाल नीला। तमालवत नीलवर्णा कृष्णवर्णा सा अस्ति। तो तमाल नीला कृपाणलेखा रणे रणे प्रतियुद्धम यस्य राज्ञः करस्पर्शम अवाप्य प्राप्य यशः प्रसूते। राजा यः अस्ति तस्य एतादृशः प्रभावः यत् तमाल नीलाजा कृपाणलेखा वर्तते सा तस्य करस्य संयोगं यदा प्राप्नोति तदा तमाल नीला सती अपि कृष्णवर्णा सती अपि कृपाणलेखा यशः प्रसूते। कीदृशं यशः प्रसूते तो शरदिन्दु पाण्डु। शरदिन्दु जः शरत्कालिकः इन्द्रः चन्द्रः तद्वत् पाण्डु शुभ्रवर्णं श्वेतवर्णं यशः प्रसूते। यह यत यशः त्रिलोक्याः आभरणं वर्तते अलंकारः वर्तते। येन यशसा एषा समग्रा त्रिलोकी अलंकृता भवति। अत्र खड्गः तमाल नीलः जः खड्गः स खड्गः कारणम् अस्ति। कस्य तो यशसः। राजा युद्धे पराजितान् करोति शत्रून् पराजयते तेन यशः तस्य वर्धते। यदि खड्गः न भवेत् तर्हि यशः अपि विजयः अपि न भवेत्। यशः न भवेत् तो खड्गः यत्र कारणं वर्तते। खड्गस्य गुणः अस्ति कृष्णः। कालः कृष्णवर्णः अस्ति खड्गः। किन्तु खड्गेन जन्यं खड्गस्य यत् कार्यं वर्तते यशः तस्य यशसः गुणः शुक्लं वर्तते। तत्कारणगुणात् कार्यगुणस्य अत्र विरुद्धता अस्ति। खड्गरूप कारणगुणः यः वर्तते कृष्णः कृष्णरूपं ततः विरुद्धं रूपं खड्गजन्य यशोरूपे कार्ये
अस्ति। एवं कारणगुणात् कार्यगुणस्य विरुद्धता यत्र वर्ण्यते तत्रापि विस्मालंकारः भवति। यतो हि लोके प्रसिद्धम् अस्ति कारणगुणान् कार्यगुणान् कारणगुणाः आरभन्ते। कारणस्य यः गुणः स एव गुणः कार्ये भवति। तंतुषु यदि रक्तवर्णः रक्तगुणः तर्हि तंतु कार्यभूते पटेपि रक्तगुणः एव भवति। ऐसा या प्रसिद्धि सा त्यक्ता। वस्तुतः समवायी कारण गुणः यः वर्तते स एव कार्यगुणस्य कारणं भवति। तो समवायी कारण गुणः यादृशः तादृशः एव गुणः समवायी कारणजन्यस्य पटादेः गुणः भवति इति वास्तवी स्थितिः अस्ति। अत्र तु खड्गः यशसः समवायी कारणं नास्ति। अतः निमित्त कारणं वर्तते तत्। तो निमित्त कारणस्य गुणाः कार्यगुणान् न आरभन्ते। यदि कुंभकारः गौरवर्णः भवति तर्हि घटः अपि गौरवर्णः उत्पद्यते इति नास्ति। कुंभकारः वर्तते निमित्त कारणम्। दण्डः निमित्त कारणम्। दण्डे दीर्घत्वं वर्तते अतः घटेपि दीर्घत्वं स्यात् इति तु नास्ति। तो नियमः अस्ति कारणगुणाः अर्थात् समवायी कारणगुणाः ये सन्ति ते कारण कार्यगुणान् आरभन्ते कार्यगुणान् जनयन्ति। किन्तु अत्र काव्यं वर्तते। अत्र कारणत्वेन समवायी कारणस्य निमित्त कारणस्य च अभेदः आश्रितः वर्तते। कारणत्वेन द्वयोः कारणयोः अभेदम् आश्रित्य अत्र एवं वर्णितः। अतः एतादृशे स्थले विरोधः प्रतीयते किन्तु विरोधः स निवर्तते कारण निमित्त कारणयोः समवायी निमित्त कारणयोः भेदात् विरोधः निवर्तते। अतः अत्र मूले एतादृशे स्थले अतिशयोक्तिः अनुप्राणिका भवति। भेदेपि अभेदः आश्रीयते। समवायी कारणं भिन्नं निमित्त कारणं च भिन्नम् एवं भेदेपि अभेदः आश्रीयते। अतिशयोक्ति अनुप्राणिका वर्तते। एवं तृतीयः विस्मालंकारः अत्र निरूपितः। अग्रे चतुर्थः उच्यते आनन्दममन्दमिमं कुवलयदललोचने ददासि त्वं। कश्चित् नायकः कांचन नायिकां प्रति कथयति कि हे कुवलय दललोचने। कुवलयस्य दलवत् लोचनम यस्याः सा। हे कुवलय दललोचने नीलकमल नयने प्रिये त्वं इमं आनंदम ददासि। अमंदम आनंदम अत्यधिकम आनंदम त्वं ददासि। तव दर्शनेन
महान आनंदः समुत्पद्यते। त्वज्जन्यः आनंदः अस्ति, तो त्वम् आनंदस्य कारणम् असि। तत्त्वया जन्यते आनंदः, त्वया एव जन्यते विरहः। किंतु त्वज्जन्यः यः विरहः वर्तते स तु विरहस्त्वयैव जनितः, त्वया एव जनितः विरहः मे शरीरं तापयति तराम्। अत्यंतं संतापयति, पीडयति, अति दुःखं ददाति। अत्र नायिका रूपं यत् कारणं वर्तते तेन जन्यं कार्यम् अस्ति पूर्वम् आनन्दः, पुनः नायिका एव विरहस्य कारणं वर्तते। अतः नायिका जन्यः अस्ति विरहः। तो नायिकायाः क्रिया वर्तते आनंदजननम्। तर्हि नायिकाजन्यस्य विरहस्यापि आनंदजननम् एव क्रिया भवेत्। किंतु विरहस्य आनंदजननं क्रिया नास्ति, दुःखजननं क्रिया वर्तते। एवं कारणस्य, नायिका रूपस्य कारणस्य अर्थात विरह कारणस्य नायिकायाः कार्यं वर्तते सुखजननम्, एवं नायिकाजन्यस्य विरहस्य कार्यं भवति दुःखजननम्। यथा कश्चित् सज्जनः पिता, तस्य कार्यं वर्तते उपकारः, और तेन जन्यः यदि पुत्रः भवति तस्य पुत्रस्य कार्यं भवेत् परापकारः, परपीडनम्। त एतत् अनुचितं वर्तते। अत्र कार्यकारणभावः यः वर्तते स अनुरूपः नास्ति। एवं चतुर्थः विस्मालंकारः अत्र वर्णितः अस्ति। विरह कारणस्य नायिकायाः कार्यं दुःखजननम्, एवं नायिका कार्यस्य विरहस्य कार्यं विपरीतं जातं। विरह कारणस्य नायिकायाः कार्यं वर्तते आनंदजननं, सुखजननं। किंतु नायिकायाः कार्यभूतः यः वर्तते विरहः, तस्य क्रिया वर्तते अत्र दुःखजननम्। अतः कारणस्य क्रियातः कार्यस्य क्रिया यत्र विरुद्धा वर्णिता। अतः चतुर्थः विस्मालंकारः उक्तः। अत्र आनंददानं शरीरतापेन विरुध्यते इति मूले उक्तम्। पुनः अग्रे वदति एवमेव अन्यत्रापि विषमत्वं ज्ञेयम्। सूत्रे यः विभागः वर्तते विस्मालंकारस्य, स विभागः उपलक्षणम् अस्ति। चत्वारः एव भेदा भवन्ति इति नास्ति। एवं अवयवावयवी भाव संबंधा अन्येपि संबंधाः यत्र अनौचित्यं भाषते
अनुपपद्यमानत्वं भवति तत्रापि विस्मालंकार स्वीकरणीयः इति उच्यते। एवं इत्यादौ अपि विषयमत्वं यथायोगम् अवगन्तव्यम्। शिशुपालवधस्य पद्ये उच्यते भगवान् कृष्णः सागरस्य एक देशे शेते, तस्य कृष्णस्य विशालः यः वर्तते कुक्षिः उदरम्, स कल्पान्ते संहारकारे उदरे एव सकलानि चतुर्दश भुवनानि स स्थापयति। सविकाशं तत्र चतुर्दश भुवनानि आसते तिष्ठन्ति। किन्तु स एव कृष्णः मदमत्ता काचित् आसीत् नायिका, तस्याः नायिकायाः असकलया दृशा, अर्थात कटाक्षेन पीतः। अस्ति यस्य सागरशयस्य यत्र सागरे शयनं कुर्वतः कृष्णस्य विपुलेन कुक्षिणा विशालेन उदरेण युगक्षये कल्पान्ते प्रलय काले भुवनानि पपिरे, भुवनानि समग्रानि पीतानि। स एव एकतमया पुरस्त्रिया मद विभ्रमा सकलया पपे पुनः, स एव पुनः पीतः। स कृष्णः विशालः पीतः यस्य उदरे, उदरेण सकलानि भुवनानि पीतानि। कया पीतः सः? तो पुरस्त्रिया, द्वारकापुरी या वर्तते तस्याः पुरः स्त्रिया पीतः। कथं पीतः? एकतमया पीतः, एका काचित् स्त्री तया एकतमया पुरस्त्रिया पीतः। कथं पीतः? दृशा, नेत्रेण। तत्रापि किम द्वाभ्याम नहीं एकया एव दृशा, तत्रापि दृक् एका संपूर्णा नास्ति। ईषत् विकसिता या वर्तते, ईषत् उन्मीलिता या वर्तते। तो मद विभ्रमा सकलया, मदेन मद्य सेवन जन्येन हर्षेण जह विभ्रमः वर्तते, आनन्दातिशयः यह वर्तते, तेन असकला या दृष्टिः वर्तते। या दृष्टिः पूर्ण रूपेण उन्मीलिता नास्ति। तो मदजन्येन विभ्रमेण आनंदेन असकला अर्ध्र उन्मीलिता अथवा अर्धार्ध्रोन्मीलिता या दृष्टि तया दृष्टिया स पपे। तो अत्रापि विस्मत्वं वर्तते। यस्य भगवतः उदरेण सकलानां भुवनानां पानं क्रियते, तो कुक्षिः अवयवः अस्ति भगवतः। अवयवी वर्तते, शरीरं भगवान् अस्ति अवयवी।
स एतादृशः विशालः स्त्रिया एक दृष्टि रूपेण करणेन असकलैक दृष्टि रूपेण करणेन स भगवान पीतः। अतः असकलैक दृक् करणक पान कर्मत्वं तस्मिन् भगवती विरुद्धं यस्य कुक्षिः एव सकलानि भूलानि अपिबत्। एवं आदिषु अपि विषमत्वं दर्शनीयम्। अत्र कुक्षि शरीरयोः अवयवावयविनोः यः योगः वर्तते स योगः समीचीनः नास्ति इति अभिप्रायः वर्तते। जगदाधारस्य जगदीश्वरस्य लोचनैक देशेन पानम विरुद्धं वर्तते। लोचनैक देश करणकम यत् पानम तस्याः पान क्रियायाः जगदाधारेण जगदीश्वरेण कृष्णेन सह संबंधः विरुद्धः अस्ति। एवं यत्रापि द्वयोः संबंधिनोः संबंधे अननुरूपत्वं वर्ण्यते तत्र विषमालंकारः। तत्र वस्तुतः अननुरूपत्वं न भवति, किंतु अतिशयोक्ति कारणात् तत्र अननुरूपत्वस्य अर्थात विरोधस्य भानं भवति। अत्र स्त्रिया पपे तो स्त्री कर्तृकम जत अत्र पानम वर्तते तत् पानम वस्तुतः दर्शनम वर्तते, अर्थात कटाक्षेण तम भगवंतम दृष्टवती इत्यर्थः वर्तते। तो पाधातोः यदि पान रूपः अर्थः गृह्यते तदा तु विरोधः भवति, किंतु दृष्टः भगवान इति उच्यते तदा काचिदपि अननुरूपता न यत्र प्रतीयते। एवं द्वयोः पदार्थयोः आभासमानः द्वयोः पदार्थयोः संसर्गे यत्र अननुरूपत्वम् आभासमानं भवति तत्र विषमालंकारः भवति इति प्रतिपादितम्। अद्य एतावदेव।